ओम श्री परमात्मने नमः। ओम श्री परमात्मने नमः। अथ पंचमोऽध्यायः। अथ पंचमोऽध्यायः। अर्जुन उवाच। अर्जुन उवाच। सन्न्यासं कर्मणां कृष्ण। सन्न्यासं कर्मणां कृष्ण। पुनर्योगं च शंससि। पुनर्योगं च शंससि। यच्छ्रेययेतयोरेकम्। यच्छ्रेययेतयोरेकम्। तन्मे ब्रूहि सुनिश्चितम्। तन्मे ब्रूहि सुनिश्चितम्। अर्जुन उवाच। सन्न्यासं कर्मणां कृष्ण। पुनर्योगं च शंससि। यच्छ्रेययेतयोरेकम्। तन्मे ब्रूहि सुनिश्चितम्। श्री भगवान उवाच। श्री भगवान उवाच। सन्न्यासः कर्मयोगश्च। सन्न्यासः कर्मयोगश्च। निःश्रेयसकरावुभौ। निःश्रेयसकरावुभौ। तयोस्तु कर्म सन्न्यासात्। तयोस्तु कर्म सन्न्यासात् कर्मयोगो विशिष्यते। कर्मयोगो विशिष्यते। श्री भगवान उवाच। सन्न्यासः कर्मयोगश्च। निःश्रेयसकरावुभौ। तयोस्तु कर्म सन्न्यासात् कर्मयोगो विशिष्यते। नेयः नित्यसन्न्यासी। नेयः नित्यसन्न्यासी। यो न द्वेष्टि न काङ्क्षति। यो न द्वेष्टि न काङ्क्षति। निर्द्वन्द्वो हि महाबाहो। निर्द्वन्द्वो हि महाबाहो। सुखं बन्धात् प्रमुच्यते। सुखं बन्धात् प्रमुच्यते। नेयः स नित्यसन्न्यासी। यो न द्वेष्टि न काङ्क्षति। निर्द्वन्द्वो हि महाबाहो। सुखं बन्धात् प्रमुच्यते। सांख्ययोगौ पृथक् बालाः। सांख्ययोगौ पृथक् बालाः। प्रवदन्ति न पंडिताः। प्रवदन्ति न पंडिताः। एकमप्यास्थितः सम्यक्। एकमप्यास्थितः सम्यक्। उभयोर्विन्दते फलम्। उभयोर्विन्दते फलम्। सांख्ययोगौ पृथक् बालाः। प्रवदन्ति न पंडिताः। एकमप्यास्थितः सम्यक्। उभयोर्विन्दते फलम्। यत्साङ्ख्यै प्राप्यते स्थानम्। यत्साङ्ख्यै प्राप्यते स्थानम्। तद्योगैरपि गम्यते। तद्योगैरपि गम्यते। एकं सांख्यं च योगं च। एकं सांख्यं च योगं च। यः पश्यति स पश्यति। यः पश्यति स पश्यति। यत्साङ्ख्यै प्राप्यते स्थानं। तद्योगैरपि गम्यते। एकं सांख्यं च योगं च। यः पश्यति स पश्यति। सन्न्यासस्तु महाबाहो। सन्न्यासस्तु महाबाहो। दुःखमाप्तुमयो गतः। दुःखमाप्तुमयो गतः। योगयुक्तो मुनिर्ब्रह्म। योगयुक्तो मुनिर्ब्रह्म। न चिरेणाधिगच्छति। न चिरेणाधिगच्छति। सन्न्यासस्तु महाबाहो। दुःखमाप्तुमयो गतः। योगयुक्तो मुनिर्ब्रह्म। न चिरेणाधिगच्छति। योगयुक्तो विशुद्धात्मा। योगयुक्तो विशुद्धात्मा। विजितात्मा जितेन्द्रियः। विजितात्मा जितेन्द्रियः। सर्वभूतात्मभूतात्मा। सर्वभूतात्मभूतात्मा।
कुर्वन्नपि न लिप्यते कुर्वन्नपि न लिप्यते योगयुक्तो विदुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मभूतात्मा कुर्वन्नपि न लिप्यते नैव किंचित् करोमीति नैव किंचित् करोमीति युक्तो मन्येत तत्त्ववित् युक्तो मन्येत तत्त्ववित् पश्यन् शृण्वन् स्पृशन् जिघ्रन् पश्यन् शृण्वन् स्पृशन् जिघ्रन् अश्नन् गच्छन् स्वपन् श्वसन् अश्नन् गच्छन् स्वपन् श्वसन् नैव किंचित् करोमीति युक्तो मन्येत तत्त्ववित् पश्यन् शृण्वन् स्पृशन् जिघ्रन् अश्नन् गच्छन् स्वपन् श्वसन् प्रलपन् विसृजन् गृह्णन् प्रलपन् विसृजन् गृह्णन् उन्मिषन् निमिषन्नपि उन्मिषन् निमिषन्नपि इन्द्रियाणि इन्द्रियार्थेषु इन्द्रियाणि इन्द्रियार्थेषु वर्तन्त इति धारयन् वर्तन्त इति धारयन् प्रलपन् विसृजन् गृह्णन् उन्मिषन् निमिषन्नपि इन्द्रियाणि इन्द्रियार्थेषु वर्तन्त इति धारयन् ब्रह्मण्याधाय कर्माणि ब्रह्मण्याधाय कर्माणि संगं त्यक्त्वा करोति यः संगं त्यक्त्वा करोति यः लिप्यते न स पापेन लिप्यते न स पापेन पद्मपत्रमिवाम्भसा पद्मपत्रमिवाम्भसा ब्रह्मण्याधाय कर्माणि संगं त्यक्त्वा करोति यः लिप्यते न स पापेन पद्मपत्रमिवाम्भसा कायेन मनसा बुद्ध्या कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि केवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति योगिनः कर्म कुर्वन्ति संगं त्यक्त्वात्मशुद्धये संगं त्यक्त्वात्मशुद्धये कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति संगं त्यक्त्वात्मशुद्धये युक्तः कर्मफलं त्यक्त्वा युक्तः कर्मफलं त्यक्त्वा शान्तिमाप्नोति नैष्ठिकीम् शान्तिमाप्नोति नैष्ठिकीम् अयुक्तः कामकारेण अयुक्तः कामकारेण फले सक्तो निबध्यते फले सक्तो निबध्यते युक्तः कर्मफलं त्यक्त्वा शान्तिमाप्नोति नैष्ठिकीम् अयुक्तः कामकारेण फले सक्तो निबध्यते सर्वकर्माणि मनसा सर्वकर्माणि मनसा सन्न्यस्यास्ते सुखं वशी सन्न्यस्यास्ते सुखं वशी नवद्वारे पुरे देहि नवद्वारे पुरे देहि नैव कुर्वन्न कारयन् नैव कुर्वन्न कारयन् सर्वकर्माणि मनसा सन्न्यस्यास्ते सुखं वशी नवद्वारे पुरे देहि नैव कुर्वन्न कारयन् न कर्तृत्वन्न कर्माणि न कर्तृत्वन्न कर्माणि लोकस्य सृजति प्रभुः लोकस्य सृजति प्रभुः न कर्मफल संयोगं न कर्मफल संयोगं स्वभावस्तु प्रवर्तते स्वभावस्तु प्रवर्तते
न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभुः न कर्मफलसंयोगं स्वभावस्तु प्रवर्तते ते कस्यचित् पापं नादत्ते कस्यचित् पापं न चैव सुकृतं विभुः न चैव सुकृतं विभुः अज्ञानेनावृतं ज्ञानम् अज्ञानेनावृतं ज्ञानम् तेन मुह्यन्ति जन्तवः तेन मुह्यन्ति जन्तवः नादत्ते कस्यचित् पापं न चैव सुकृतं विभुः अज्ञानेनावृतं ज्ञानं तेन मुह्यन्ति जन्तवः ज्ञानेन तु तदज्ञानं ज्ञानेन तु तदज्ञानं येषान्नाशितमात्मनः येषान्नाशितमात्मनः तेषाम् आदित्यवज्ञानं तेषाम् आदित्यवज्ञानं प्रकाशयति तत्परम् प्रकाशयति तत्परम् ज्ञानेन तु तदज्ञानं येषान्नाशितमात्मनः तेषाम् आदित्यवज्ञानं प्रकाशयति तत्परम् तद्बुद्धयस्तदात्मानः तद्बुद्धयस्तदात्मानः तनिष्ठास्तत्परायणाः तनिष्ठास्तत्परायणाः गच्छन्त्य पुनरावृत्तिं गच्छन्त्य पुनरावृत्तिं ज्ञाननिर्धूतकल्मषाः ज्ञाननिर्धूतकल्मषाः तद्बुद्धयस्तदात्मानः तनिष्ठास्तत्परायणाः गच्छन्त्य पुनरावृत्तिं ज्ञाननिर्धूतकल्मषाः विद्या विनय संपन्ने विद्या विनय संपन्ने ब्राह्मणे गविहस्तिनि ब्राह्मणे गविहस्तिनि शुनिच्चैव श्वपाके च शुनिच्चैव श्वपाके च पंडिता समदर्शिनः पंडिता समदर्शिनः विद्या विनय संपन्ने ब्राह्मणे गविहस्तिनि शुनिच्चैव श्वपाके च पंडिता समदर्शिनः इहैर्वतैर्जितः सर्गः इहैर्वतैर्जितः सर्गः येषां साम्ये स्थितं मनः येषां साम्ये स्थितं मनः निर्दोषं हि समं ब्रह्म निर्दोषं हि समं ब्रह्म तस्माद् ब्रह्मणि ते स्थिताः तस्माद् ब्रह्मणि ते स्थिताः इहैर्वतैर्जितः सर्गः येषां साम्ये स्थितं मनः निर्दोषं हि समं ब्रह्म तस्माद् ब्रह्मणि ते स्थिताः न प्रहृष्येत् प्रियं प्राप्य न प्रहृष्येत् प्रियं प्राप्य नोद्विजेत् प्राप्य चाप्रियं नोद्विजेत् प्राप्य चाप्रियं स्थिरबुद्धिरसम्मूढः स्थिरबुद्धिरसम्मूढः ब्रह्मविद् ब्रह्मणि स्थितः ब्रह्मविद् ब्रह्मणि स्थितः न प्रहृष्येत् प्रियं प्राप्य नोद्विजेत् प्राप्य चाप्रियं स्थिरबुद्धिरसम्मूढः ब्रह्मविद् ब्रह्मणि स्थितः बाह्यस्पर्शे स्वशक्तात्मा बाह्यस्पर्शे स्वशक्तात्मा विन्दत्यात्मनि यत्सुखं विन्दत्यात्मनि यत्सुखं स ब्रह्मयोगयुक्तात्मा स ब्रह्मयोगयुक्तात्मा सुखम् अक्षयमश्नुते सुखम् अक्षयमश्नुते
बाह्यस्पर्शे स्वसक्तात्मा विन्दत्यात्मनि यत्सुखम् स ब्रह्मयोगयुक्तात्मा सुखम् अक्षयमश्नुते। यहि संस्पर्शजा भोगाः यहि संस्पर्शजा भोगाः दुःखयोनय एव ते दुःखयोनय एव ते आद्यन्तवन्त कौन्तेय आद्यन्तवन्त कौन्तेय न तेषु रमते बुधः न तेषु रमते बुधः। ये हि संस्पर्शजा भोगाः दुःखयोनय एव ते आद्यन्तवन्त कौन्तेय न तेषु रमते बुधः। शक्नोति हैव यः सोढुम् शक्नोति हैव यः सोढुम् प्राक्शरीरविमोक्षणात् प्राक्शरीरविमोक्षणात् कामक्रोधोद्भवं वेगं कामक्रोधोद्भवं वेगं स युक्तः स सुखी नरः स युक्तः स सुखी नरः। शक्नोति हैव यः सोढुम् प्राक्शरीरविमोक्षणात् कामक्रोधोद्भवं वेगं स युक्तः स सुखी नरः। योऽन्तः सुकोऽन्तरा रामः योऽन्तः सुकोऽन्तरा रामः तथान्तर्ज्योतिरेव यः तथान्तर्ज्योतिरेव यः स योगी ब्रह्मनिर्वाणम् स योगी ब्रह्मनिर्वाणम् ब्रह्मभूतोऽधिगच्छति ब्रह्मभूतोऽधिगच्छति। योऽन्तः सुकोऽन्तरा रामः तथान्तर्ज्योतिरेव यः स योगी ब्रह्मनिर्वाणम् ब्रह्मभूतोऽधिगच्छति। लभन्ते ब्रह्मनिर्वाणम् लभन्ते ब्रह्मनिर्वाणम् ऋषयः क्षीणकल्मषाः ऋषयः क्षीणकल्मषाः छिन्नद्वैधायतात्मानः छिन्नद्वैधायतात्मानः सर्वभूतहिते रताः सर्वभूतहिते रताः लभन्ते ब्रह्मनिर्वाणम् ऋषयः क्षीणकल्मषाः छिन्नद्वैधायतात्मानः सर्वभूतहिते रताः। कामक्रोधवियुक्तानां कामक्रोधवियुक्तानां यतीनां यतचेतसां यतीनां यतचेतसाम् अभितो ब्रह्मनिर्वाणम् अभितो ब्रह्मनिर्वाणम् वर्तते विदितात्मनां वर्तते विदितात्मनां कामक्रोधवियुक्तानां यतीनां यतचेतसाम् अभितो ब्रह्मनिर्वाणम् वर्तते विदितात्मनाम्। स्पर्शान् कृत्वा बहिर्बाह्यान् स्पर्शान् कृत्वा बहिर्बाह्यान् चक्षुश्चैवान्तरे भ्रुवोः चक्षुश्चैवान्तरे भ्रुवोः प्राणापानौ समौ कृत्वा प्राणापानौ समौ कृत्वा नासाभ्यन्तरचारिणौ नासाभ्यन्तरचारिणौ स्पर्शान् कृत्वा बहिर्बाह्यान् चक्षुश्चैवान्तरे भ्रुवोः प्राणापानौ समौ कृत्वा नासाभ्यन्तरचारिणौ यतेन्द्रियमनोबुद्धिः यतेन्द्रियमनोबुद्धिः मुनिर्मोक्षपरायणः मुनिर्मोक्षपरायणः
विगते चाभयक्रोधः विगते चाभयक्रोधः यः सदा मुक्त एव सः यः सदा मुक्त एव सः यतेन्द्रियमनोबुद्धिः मुनिर्मोक्षपरायणः विगते चाभयक्रोधः यः सदा मुक्त एव सः भोक्तारं यज्ञतपसां सर्वलोकमहेश्वरं सर्वलोकमहेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिमृच्छति भोक्तारं यज्ञतपसां सर्वलोकमहेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिमृच्छति. In the Srimad Bhagavad Gita, in the 18th chapter, Lord Krishna says this, 18:71. Shraddhavananasuyascha Shrinuyadapi yo narah sopi muktas shubhal lokan prapnuyat punya karmanam. Let's see the meaning. The person who has trust in this Shastra and who does not find fault with this Shastra, even if he merely listens to this teaching, let me repeat again, even if he merely listens to this teaching, he also on death would gain the auspicious worlds of those who do good karmas. Which means just listening to the Srimad Bhagavad Gita is a good karma. So, please subscribe to my YouTube channel Gita Reciting at Your Convenience. And more importantly, please like and share this video because you could be instrumental in helping somebody add a good karma in their account somewhere around the world. Hare Krishna.